ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 9,100तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 9,100तमे पाठे अस्माभिः तत्र गेष् धातुः यः अन्विच्छायाम् उच्यते तत्र ग्लेष् इत्येवं रीत्यापि केचन तं धातुं कथयन्ति। अतः तस्य धातोः ग्लेशते ग्लेशन्ते ग्लेशन्ते इत्यादीनि रूपाणि दृष्टानि। तदनन्तरं पेष् प्रयत्ने जेष् णेष् एष् प्रेष् गतौ रेष् हेष् ह्रेष् अव्यक्ते शब्दे कासृ शब्दकुत्सायां भासृ दीप्तौ णासृ रासृ शब्दे अणसे कौटिल्ये भ्यस भये आङः शसि इच्छायां ग्रसु ग्लसु अदने ईह चेष्टायां वहिमहि वृद्धौ पठितं तथा अहि गतौ च पठितः धातुः इति एतावन्तः धातवः अस्माभिः गते पाठे पठिताः। तत्र अयं यः पाठः प्रवृत्तः तस्य पाठस्य अन्ते व्याख्यायाः याः पङ्क्तयः आसन् ताः इत्थम् आसन्। कासाञ्चक्र इति एवं खलु। ततः अग्रे उक्तं कास् प्रत्ययादित्यां णासृधातुर्णसधातुश्च णोपदेशः आङः शसीति आङः परः शसि धातुः इच्छायामित्यर्थः। ईहेत्यारभ्य काश्रुधातुवर्जं घुषि कान्तीत्यतः प्राक् हकारान्ताः। एते धातवः अस्माभिः पठिताः। ततः अग्रे पठनीयं वर्तते, नाम व्याख्यायाः एतावान् भागः अस्माभिः स्पृष्टः। तदधुना भुवादिप्रकरणस्यास्य अस्माकं क्रमे 10,100तमस्य पाठस्य आरम्भो भवति। तत्र अहिगतौ इति योऽयं धातुः गतपाठस्य अन्ते पठितः ततः अग्रिमः धातुः अधुना अस्माभिः अत्र पठ्यते। तत्र मूले गर्ह गल्ह कुत्सायाम् इति कुत्सार्थपरं धातुद्वयम् अत्र पठितं वर्तते। तत्र गर्ह इत्यस्य लिटः एकं रूपं प्रदत्तं वर्तते, गल्ह इत्यस्यापि उभयोः जगर्हे जगल्हे इति एकमेकं लिटः रूपं प्रदत्तं वर्तते। अन्यानि रूपाणि वयं वदामः। तत्र गरहते गरहेते गरहन्ते गरहसे गरहेते गरहध्वे ग्रहे ग्रहावहे ग्रहामहे इति लटि रूपाणि भवन्ति। तदनन्तरं लिटि जगर्हे जगर्हाते जगर्हिरे जगर्हिषे जगर्हाथे जगर्हिध्वे जगर्हे जगर्हिवहे जगर्हिमहे एवं खलु। सकर्मकौ भवतः एतौ धातु अग्रे कथयति नैव अग्रे कः लकारः भवति लुट् लकारः। अतः गर्हिता गर्हितारौ गर्हितारः गर्हितासे गर्हितासाथे गर्हिताध्वे गर्हिताहे गर्हितास्वहे गर्हितास्महे। ततः लृट् गर्हिष्यते गर्हिष्येते गर्हिष्यन्ते गर्हिष्यसे गर्हिष्येथे गर्हिष्यध्वे गर्हिष्ये गर्हिष्यावहे गर्हिष्यामहे। ततः लोट् गरहतां गरहेतां गरहन्तां गरहस्व गरहेतां गरहध्वं गरहै गरहावहै गरहामहै। ततः लङ्
अगर्हता अगर्हेताम् अगर्हन्ता अगर्हतः अगर्हेताम् अगर्हध्वम् अगर्हे अगर्हावहि अगर्हामहि। ततः लिङ् गर्हेता गर्हेयातां गर्हेरन् गर्हेथाः गर्हेयाता गर्हेथा गर्हेयाथां गर्हेध्वं गर्हेय गर्हेवहि गर्हेमहि। आशीलिङ्लकारः भवति अग्रे। गर्हिशीष्ट गर्हिषीयास्तां गर्हिषीरन् गर्हिशीष्ठाः गर्हिषीयास्तां गर्हिषीरन् गर्हिशीष्ठाः गर्हि नैव आम् गर्हिशीष्ठाः गर्हिषीयास्तां गर्हिषीध्वं गर्हिषीय गर्हिषीवहि गर्हिषीमहि। गर्हिषीध्वं गर्हिषीध्वं यतोहि इण्णन्तः खलु धातुः अयम्, अतः विभाषेटः इति प्रवर्तते वा इति विचिन्तनीयम्। अस्तु अग्रे लुङ् अगर्हिष्टा अगर्हिषाताम् अगर्हिषत अगर्हिष्ठाः अगर्हिषाताम् अगर्हिध्वम् अगर्हिध्वम् अगर्हिषि अगर्हिष्वहि अगर्हिष्महि। ततः अग्रे भवति लृङ् लकारः अगर्हिष्यता अगर्हिष्येताम् अगर्हिष्यन्त अगर्हिष्यथाः अगर्हिष्येताम् अगर्हिष्यध्वम् अगर्हिष्ये अगर्हिष्यावहे नैव अगर्हिष्यावहि अगर्हिष्यामहि। अग्रे गल्लः इति अयमपि कुत्सार्थे एव धातुः भवति। तत्र लटि गल्हते गल्हेते गल्हन्ते गल्हसे गल्हेते गल्हत्वे गल्हे गल्हावहे गल्हामहे। तदनन्तरं लिट् जगल्हे जगल्हाते जगल्हिरे जगल्हिषे जगल्हाथे जगल्हिध्वे जगल्हे जगल्हिवहे जगल्हिमहे। तदनन्तरं लुट् गल्हिता गल्हितारौ गल्हितारः गल्हितासे गल्हितासाथे गल्हिताध्वे गल्हिताहे गल्हितास्वहे गल्हितास्महे। तदनन्तरं अग्रे भवति लृट् गल्हिष्यते गल्हिष्येते गल्हिष्यन्ते गल्हिष्यसे गल्हिष्येथे गल्हिष्यध्वे गल्हिष्ये गल्हिष्यावहे गल्हिष्यामहे। ततः अग्रे भवति लोट् गल्हतां गल्हेतां गल्हन्तां गल्हस्व गल्हेथां गल्हत्वं गल्है गल्हावहै गल्हामहै। लङ् अगल्हता अगल्हेताम् अगल्हन् अगल्हन्ता अगल्हथाः अगल्हेथाम् अगल्हध्वम् अगल्हे अगल्हावहि अगल्हामहि। ततः लिङ्लकारः गल्हेता गल्हेयातां गल्हेरन् गल्हेथाः गल्हेयाथां गल्हेध्वं गल्हेय गल्हेवहि गल्हेमहि। आशीलिङ्लकारः गल्हिषीष्ट गल्हिषीयास्तां गल्हिषीरन् गल्हिषीष्ठाः गल्हिषीयास्तां गल्हिषीध्वं गल्हिषीध्वं गल्हिषीय गल्हिषीवहि गल्हिषीमहि। ततः लुङ् अगल्हिष्टा अगल्हिषाताम् अगल्हिषत अगल्हिष्ठाः अगल्हिषाताम् अगल्हिध्वम् अगल्हिध्वम् अगल्हिषि अगल्हिष्वहि अगल्हिष्महि। लृङ् अगल्हिष्यता अगल्हिष्येताम् अगल्हिष्यन्त अगल्हिष्यथाः अगल्हिष्येताम् अगल्हिष्यध्वम् अगल्हिष्ये अगल्हिष्यावहि अगल्हिष्यामहि। समीचीनम्। अग्रे कथयति मूले बर्ह बल्ह प्राधान्ये ओष्ठ्यादि नाम एतौ द्वौ धातु ओष्ठ्यादि भवतः इति भावः प्राधान्यार्थे। तत्र लटि बर्हते बर्हाते बर्हन्ते बर्हसे बर्हाथे बर्हत्वे बर्हे बर्हावहे बर्हामहे। ततः लिट् बबर्हे बबर्हाते बबर्हिरे बबर्हिषे बबर्हाथे बबर्हिध्वे बबर्हे बबर्हिवहे बबर्हिमहे। एवं खलु। तदनन्तरं लुट् बर्हिता बर्हितारौ बर्हितारः बर्हितासे बर्हितासाथे बर्हिताध्वे बर्हिताहे बर्हितास्वहे बर्हितास्महे। ततः लृट् बर्हिष्यते बर्हिष्येते बर्हिष्यन्ते बर्हिष्यसे बर्हिष्येथे बर्हिष्यध्वे बर्हिष्ये बर्हिष्यावहे बर्हिष्यामहे। ततः लोट्
बर्हतां बर्हेतां बर्हन्तां बर्हस्व बर्हेतां बर्हध्वं बर्है बर्हावहै बर्हामहै। ततः लङ् अबर्हता अबर्हेताम् अबर्हन्त अबर्हथाः अबर्हेताम् अबर्हध्वम् अबर्हे अबर्हावहि अबर्हामहि। ततः लिङ् बर्हेता बर्हेयातां बर्हेरन् बर्हेथाः बर्हेयाथां बर्हेध्वं बर्हेय बर्हेवहि बर्हेमहि। आशिलिङ् बर्हिषीष्ट बर्हिषीयास्तां बर्हिषीरन् बर्हिषीष्ठाः बर्हिषीयास्थां बर्हिषीध्वं बर्हिषीय बर्हिषीवहि बर्हिषीमहि। ततः लुङ् अबर्हिष्ट अबर्हिषाताम् अबर्हिषत अबर्हिष्ठाः अबर्हिषाथाम् अबर्हिध्वम् अबर्हिध्वम् अबर्हिषि अबर्हिष्वहि अबर्हिष्महि। लृङ् अबर्हिष्यत अबर्हिष्येताम् अबर्हिष्यन्त अबर्हिष्यथाः अबर्हिष्येताम् अबर्हिष्यध्वम् अबर्हिष्ये अबर्हिष्यावहि अबर्हिष्यामहि। तदनन्तरं बल्ह इति धातुः। लटि बल्हते बल्हेते बल्हन्ते बल्हसे बल्हेथे बल्हद्वे बल्हे बल्हावहे बल्हामहे। लिटि बबल्हे बबल्हाते बबल्हिरे बबल्हिषे बबल्हाते बबल्हिद्वे बबल्हिड्वे बबल्हे बबल्हिवहे बबल्हिमहे। लुट् बल्हिता बल्हितारु बल्हितारः बल्हितासे बल्हितासाथे बल्हिताद्वे बल्हिताहे बल्हितास्वहे बल्हितास्महे। लृट् बल्हिष्यते बल्हिष्येते बल्हिष्यन्ते बल्हिष्यसे बल्हिष्येथे बल्हिष्यद्वे बल्हिष्ये बल्हिष्यावहे बल्हिष्यामहे। ततः लोट् बल्हतां बल्हेतां बल्हन्तां बल्हस्व बल्हेतां बल्हध्वं बल्है बल्हावहै बल्हामहै। लङ् अबल्हत अबल्हेताम् अबल्हन्त अबल्हथाः अबल्हेताम् अबल्हध्वम् अबल्हे अबल्हावहि अबल्हामहि। ततः लिङ् बल्हेत बल्हेयातां बल्हेरन् बल्हेथाः बल्हेयाथां बल्हेध्वं बल्हेय बल्हेवहि बल्हेमहि। ततः आशिलिङ् बल्हिषीष्ट बल्हिषीयास्तां बल्हिषीरन् बल्हिषीष्ठाः बल्हिषीयास्थां बल्हिषीध्वं बल्हिषीय बल्हिषीवहि बल्हिषीमहि। तदनन्तरं लुङ् अबल्हिष्ट अबल्हिषाताम् अबल्हिषत अबल्हिष्ठाः अबल्हिषाथाम् अबल्हिध्वम् अबल्हिध्वम् अबल्हिषि अबल्हिष्वहि अबल्हिष्महि। ततः लृङ् अबल्हिष्यत अबल्हिष्येताम् अबल्हिष्यन्त अबल्हिष्यथाः अबल्हिष्येताम् अबल्हिष्यध्वम् अबल्हिष्ये अबल्हिष्यावहि अबल्हिष्यामहि। तदनन्तरम् अग्रे धातुद्वयं भवति वर्ह वल्ह इति। केषु अर्थेषु भवति इति चेत् अग्रे कथयति मूले परिभाषणहिंसाच्छादनेषु परिभाषणार्थे भवति हिंसार्थे भवति आच्छादनार्थे च एतद् धातुद्वयं भवति। आम् तर्हि तत्र वर्ह इति अस्ति आदौ कथयति अग्रे कथयति मूले दन्त्योष्ठादि इति नाम तत्र वकारादि वकारस्य दन्त्योष्ठ्यं नाम धातुद्वयं दन्त्योष्ठादित्वं भजते। तर्हि केचित्तु पूर्वयोः दन्त्योष्ठ्यादिताम् अनयोः ओष्ठ्यादितान् चाहुः। पूर्वं यौ वर्तेते तयोः दन्त्योष्ठ्यादित्वम् अर्थात् बर्ह बल्ह इत्यस्य स्थाने वर्ह वल्ह इति केचन पठन्ति। अनयोः ओष्ठ्यादितान् अनयोः तत्र बर्ह बल्ह इत्येवं रीत्या नाम वैपरीत्येन पठन्ति। केचन पूर्वं वर्ह वल्ह इति पठन्ति पश्चाच्च बर्ह बल्ह इति पठन्ति केचन पूर्वं बर्ह बल्ह इति पठन्ति पश्चाच्च वर्ह वल्ह इति पठन्ति इति भावः इति भावः इति आहुः नाम इति कथयन्ति इति भावः। अस्तु।
तर्हि आदौ वर्हधातोः रूपाणि वदामः। वर्हते, वर्हेते, वर्हन्ते, वर्हसे, वर्हेथे, वर्हध्वे, वर्हे, वर्हावहे, वर्हामहे। ततः लिट्। ववर्हे, ववर्हाते, ववर्हिरे, ववर्हिषे, ववर्हाथे, ववर्हिध्वे, ववर्हे, ववर्हिवहे, ववर्हिमहे। तदनन्तरं लुट्। वर्हिता, वर्हितारौ, वर्हितारः, वर्हितासे, वर्हितासाथे, वर्हिताध्वे, वर्हिताहे, वर्हितास्वहे, वर्हितास्महे। ततः लृट्। वर्हिष्यते, वर्हिष्येते, वर्हिष्यन्ते, वर्हिष्यसे, वर्हिष्येथे, वर्हिष्यध्वे, वर्हिष्ये, वर्हिष्यावहे, वर्हिष्यामहे। ततः लोट्। वर्हतां, वर्हेतां, वर्हन्तां, वर्हस्व, वर्हेतां, वर्हध्वं, वर्है, वर्हावहै, वर्हामहै। ततः लङ्। अवर्हत, अवर्हेताम्, अवर्हन्त, अवर्हथाः, अवर्हेथाम्, अवर्हध्वम्, अवर्हे, अवर्हावहि, अवर्हामहि। ततः विधिलिङ्गकारः। वर्हेत, वर्हेयातां, वर्हेरन्, वर्हेथाः, वर्हेयाथां, वर्हेध्वं, वर्हेय, वर्हेवहि, वर्हेमहि। ततः आशीलिङ्गकारः। वर्हिशीष्ट, वर्हिषीयास्तां, वर्हिषीरन्, वर्हिशीष्ठाः, वर्हिषीयास्थां, वर्हिषीध्वं, वर्हिषीध्वं, वर्हिषीय, वर्हिषीवहि, वर्हिषीमहि। लुङ्। अवर्हिष्ट, अवर्हिषाताम्, अवर्हिषत, अवर्हिष्ठाः, अवर्हिषाथाम्, अवर्हिध्वम्, अवर्हिध्वम्, अवर्हिषि, अवर्हिष्वहि, अवर्हिष्महि। लृङ्। अवर्हिष्यत, अवर्हिष्येताम्, अवर्हिष्यन्त, अवर्हिष्यथाः, अवर्हिष्येथाम्, अवर्हिष्यध्वम्, अवर्हिष्ये, अवर्हिष्यावहि, अवर्हिष्यामहि। समीचीनं। तदनन्तरं वल्ह। वल्हते, वल्हेते, वल्हन्ते, वल्हसे, वल्हेते, वल्हध्वे, वल्हे, वल्हावहे, वल्हामहे। लिट्। ववल्हे, ववल्हाते, ववल्हिरे, ववल्हिषे, ववल्हाते, ववल्हिध्वे, ववल्हिढ्वे, ववल्हे, ववल्हिवहे, ववल्हिमहे। लुट्। वल्हिता, वल्हितारौ, वल्हितारः, वल्हितासे, वल्हितासाथे, वल्हिताध्वे, वल्हिताहे, वल्हितास्वहे, वल्हितास्महे। ततः लृट्। वल्हिष्यते, वल्हिष्येते, वल्हिष्यन्ते, वल्हिष्यसे, वल्हिष्येथे, वल्हिष्यध्वे, वल्हिष्ये, वल्हिष्यावहे, वल्हिष्यामहे। लोट्। वल्हतां, वल्हेतां, वल्हन्तां, वल्हस्व, वल्हेथां, वल्हध्वं, वल्है, वल्हावहै, वल्हामहै। लङ्। अवल्हत, अवल्हेताम्, अवल्हन्त, अवल्हथाः, अवल्हेथाम्, अवल्हध्वम्, अवल्हे, अवल्हावहि, अवल्हामहि। लिङ्। वल्हेत, वल्हेयातां, वल्हेरन्, वल्हेथाः, वल्हेयाथां, वल्हेध्वं, वल्हेय, वल्हेवहि, वल्हेमहि। आशीलिङ्गकारः। वल्हिशीष्ट, वल्हिषीयास्तां, वल्हिषीरन्, वल्हिशीष्ठाः, वल्हिषीयास्थां, वल्हिषीध्वं, वल्हिषीध्वं, वल्हिषीय, वल्हिषीवहि, वल्हिषीमहि। लुङ्। अवल्हिष्ट, अवल्हिषाताम्, अवल्हिषत, अवल्हिष्ठाः, अवल्हिषाथाम्, अवल्हिध्वम्, अवल्हिढ्वम्, अवल्हिषि, अवल्हिष्वहि, अवल्हिष्महि। लृङ्। अवल्हिष्यत, अवल्हिष्येताम्, अवल्हिष्यन्त, अवल्हिष्यथाः, अवल्हिष्येथाम्, अवल्हिष्यध्वम्, अवल्हिष्ये, अवल्हिष्यावहि, अवल्हिष्यामहि। समीचीनम्। अग्रे वर्तते प्लीह गतौ इति। अत्र लघुपदगुणः द्रष्टव्यः। अतः लिटि, लटि, प्लेहते, प्लेहेते, प्लेहन्ते, प्लेहसे, प्लेहेते, प्लेहध्वे, प्लेहे, प्लेहावहे, प्लेहामहे। लिटः रूपं मूले प्रदत्तं वर्तते पिप्लिहे। अतः पिप्लिहे, पिप्लिहाते, पिप्लिहिरे, पिप्लिहिषे, पिप्लिहाथे, पिप्लिहिध्वे, पिप्लिहिढ्वे, पिप्लिहे,
पिप्लिवहे पिप्लिमहे, पिप्लिवहे पिप्लिमहे, प्लिह इति अस्ति खलु, पिप्लिहिव एवं प्लिह, पिप्लिहिवहे पिप्लिहिमहे एवं खलु। प्लिह हकारान्तत्वं वर्तते खलु अतः। अस्तु, लुट् प्लेहिता प्लेहितारो प्लेहितारः, प्लेहितासे प्लेहितासाथे प्लेहिताद्वे, प्लेहिताहे प्लेहितास्वहे प्लेहितास्महे, ततः लृट्। प्लेहिष्यते प्लेहिष्येते प्लेहिष्यन्ते प्लेहिष्यसे प्लेहिष्येथे प्लेहिष्यध्वे, प्लेहिष्ये प्लेहिष्यावहे प्लेहिष्यामहे, ततः लोट्। प्लेहतां प्लेहेतां प्लेहन्तां, प्लेहस्व प्लेहेतां प्लेहध्वं, प्लेहे प्लेहावहि, प्लेहे प्लेहे प्लेहावहे, प्लेहै प्लेहावहै प्लेहामहै, ततः लङ्। अप्लेहता अप्लेहेताम् अप्लेहन्त, अप्लेहताः अप्लेहेताम् अप्लेहध्वम्, अप्लेहे अप्लेहावहि अप्लेहामहि, ततः विधिलिङ्गलकारः। प्लेहेत प्लेहेयातां प्लेहेरन्, प्लेहेताः प्लेहेयातां प्लेहेध्वम्, प्लेहेय प्लेहेवहि प्लेहेमहि। अग्रे लुङ्। प्लेहिशीष्ट प्लेहिषीयास्तां प्लेहिषीरन्, प्लेहिशीष्ठाः प्लेहिषीयास्तां प्लेहिषीध्वं प्लेहिषीध्वम्, प्लेहिषीय प्लेहिषीवहि प्लेहिषीमहि, ततः लृङ्लकारः। तत्र अप्लेहिष्ट अप्लेहिषाताम् अप्लेहिषत, अप्लेहिष्ठाः अप्लेहिषाताम् अप्लेहिध्वम् अप्लेहिध्वम्, अप्लेहिषि अप्लेहिष्वहि अप्लेहिष्महि, ततः लृङ्। अप्लेहिष्यत अप्लेहिष्येताम् अप्लेहिष्यन्त, अप्लेहिष्यथाः अप्लेहिष्येताम् अप्लेहिष्यध्वम्, अप्लेहिष्ये अप्लेहिष्यावहि अप्लेहिष्यामहि, समीचीनं। ततः अग्रे भवति मूले वेहृ जेहृ बाहृ प्रयत्ने त्रयः रिदितः वर्तन्ते ते धातवः। मूले कथयति आद्यो दन्त्योष्ठ्यादिः नाम वकारादिः इत्यर्थः, अन्त्यः केवलोष्ठ्यादिः नाम बाहृ इति। उभावपि ओष्ठ्यादी इत्येके दन्त्योष्ठ्यादी इत्यपरे। जेहति जेहतिर्गत्यर्थोऽपि नाम जेहति अर्थात् जेहरि इति धातुः यः वर्तते सः गत्यर्थकोऽपि वर्तते। तत्र बाहृधातोः लिटः एकमेव रूपं दत्तं बबाहे। धातुत्रयस्यापि सर्वाणि रूपाणि वयं वदिष्यामः। तत्र आदौ तावत् उच्यते धातुः वर्तते वेहृ इति, एवं खलु तस्य रूपाणि। वेहते वेहेते वेहन्ते वेहसे वेहेते वेहध्वे, वेहे वेहावहे वेहामहे। लिटि विवेहे विवेहाते विवेहिरे, विवेहिषे विवेहाथे विवेहिध्वे, विवेहे विवेहिवहे विवेहिमहे, ततः लुट्। वेहिता वेहितारो वेहितारः, वेहितासे वेहिताध्वे वेहिताहे वेहितास्वे वेहिताहे नैव वेहितासे वेहितास्वहे वेहितासे वेहितासाथे वेहिताध्वे वेहिताहे वेहितास्वहे वेहितास्महे। अस्तु, लृट्। वेहिष्यते वेहिष्येते वेहिष्यन्ते वेहिष्यसे वेहिष्येथे वेहिष्यध्वे, वेहिष्ये वेहिष्यावहे वेहिष्यामहे, ततः लोट्। वेहतां वेहेतां वेहन्तां वेहस्व वेहेतां वेहध्वं, वेहै वेहावहै वेहामहै। लङ्। अवेहता अवेहेताम् अवेहन्त, अवेहथाः अवेहेताम् अवेहध्वम्, अवेहे अवेहावहि अवेहामहि। विधिलिङ्गलकार। वेहेत वेहेयातां वेहेरन्, वेहेथाः वेहेयातां वेहेध्वम्,
वेहेय वेहेवहि वेहेमहि। ततः आशीलिङ् लकारः। वेहिशीष्ट वेहिषियास्तां वेहिषीरन् वेहिशीष्ठाः वेहिषियास्थां वेहिषीध्वं वेहिषीय वेहिषीवहि वेहिषीमहि। ततः लुङ् अवेहिष्ट अवेहिषाताम् अवेहिषत अवेहिष्ठाः अवेहिषाथाम् अवेहिध्वम् अवेहिढ्वम् अवेहिषि अवेहिष्वहि अवेहिष्महि। लृङ् अवेहिष्यत अवेहिष्येताम् अवेहिष्यन्त अवेहिष्यथाः अवेहिष्येथाम् अवेहिष्यध्वम् अवेहिष्ये अवेहिष्यावहि अवेहिष्यामहि। सम्यक्। तदनन्तरं जेहृ इति भवति खलु अग्रधातुः। तस्य रूपाणि अयं गत्यर्थकोऽपि इत्यपि उक्तं खलु, प्रयत्नार्थस्तु अस्ति एव। लटि जेहते जेहेते जेहन्ते जेहसे जेहेथे जेहध्वे जेहे जेहावहे जेहामहे। ततः लिट् जिजेहे जिजेहाते जिजेहिरे जिजेहिषे जिजेहाथे जिजेहिध्वे जिजेहे जिजेहिवहे जिजेहिमहे। लुट् जेहिता जेहितारौ जेहितारः जेहितासे जेहितासाथे जेहिताध्वे जेहिताहे जेहितास्वहे जेहितास्महे। लृट् जेहिष्यते जेहिष्येते जेहिष्यन्ते जेहिष्यसे जेहिष्येथे जेहिष्यध्वे जेहिष्ये जेहिष्यावहे जेहिष्यामहे। लोट् जेहतां जेहेतां जेहन्तां जेहस्व जेहेतां जेहध्वं जेहै जेहावहै जेहामहि। ततः लङ् अजेहत अजेहेताम् अजेहन्त अजेहथाः अजेहेताम् अजेहध्वम् अजेहे अजेहावहि अजेहामहि। ततः लिङ् जेहेत जेहेयातां जेहेरन् जेहेथाः जेहेयातां जेहेध्वं जेहेय जेहेवहि जेहेमहि। आशीलिङ् जेहिशीष्ट जेहिषियास्तां जेहिषीरन् जेहिशीष्ठाः जेहिषियास्थां जेहिषीध्वं जेहिषीध्वं जेहिषीय जेहिषीवहि जेहिषीमहि। ततः लुङ् अजेहिष्ट अजेहिषाताम् अजेहिषत अजेहिष्ठाः अजेहिषाथाम् अजेहिध्वम् अजेहिढ्वम् अजेहिषि अजेहिष्वहि अजेहिष्महि। ततः लृङ् अजेहिष्यत अजेहिष्येताम् अजेहिष्यन्त अजेहिष्यथाः अजेहिष्येथाम् अजेहिष्यध्वम् अजेहिष्ये अजेहिष्यावहि अजेहिष्यामहि। तदनन्तरं बाहृधातुः। बाहते बाहेते बाहन्ते बाहसे बाहेथे बाहध्वे बाहे बाहावहे बाहामहे। लिट् बबाहे बबाहाते बबाहिरे बबाहिषे बबाहाथे बबाहिध्वे बबाहिढ्वे बबाहे बबाहिवहे बबाहिमहे। तदनन्तरं लुट् बाहिता बाहितारौ बाहितारः बाहितासे बाहितासाथे बाहिताध्वे बाहिताहे बाहितास्वहे बाहितास्महे। लृट् बाहिष्यते बाहिष्येते बाहिष्यन्ते बाहिष्यसे बाहिष्येथे बाहिष्यध्वे बाहिष्ये बाहिष्यावहे बाहिष्यामहे। लोट् बाहतां बाहेतां बाहन्तां बाहस्व बाहेतां बाहध्वं बाहै बाहावहै बाहामहै। लङ् अबाहत अबाहेताम् अबाहन्त अबाहथाः अबाहेताम् अबाहध्वम् अबाहे अबाहावहि अबाहावहि अबाहामहि। आशीलिङ् लकारः। बाहेत बाहेयातां बाहेरन् बाहेथाः बाहेयातां बाहेध्वं बाहेय बाहेवहि बाहेमहि। ततः आशीलिङ् लकारः। बाहिशीष्ट बाहिषियास्तां बाहिषीरन् बाहिशीष्ठाः बाहिषियास्थां बाहिषीध्वं बाहिषीढ्वं बाहिषीय बाहिषीवहि बाहिषीमहि। ततः लङ् अबाहिष्ट अबाहिषाताम् अबाहिषत अबाहिष्ठाः अबाहिषाथाम् अबाहिध्वम् अबाहिढ्वम् अबाहिषि अबाहिष्वहि अबाहिष्महि। ततः लृङ्
अवाहिष्यत अवाहिष्येताम् अवाहिष्यन्त अवाहिष्यथाः अवाहिष्येथाम् अवाहिष्यध्वम् अवाहिष्ये अवाहिष्यावहि अवाहिष्यामहि। तदनन्तरम् अग्रे धातुः भवति मूले द्राहृनिद्राक्षये निक्षेपे इत्येके एवं खलु। तत्र निद्रायाः क्षये अथवा निद्रायाः विक्षेपे अथवा निक्षेपार्थे अयं धातुः भवति। समीचीनं। तर्हि अकर्मकः अयं धातुः। लटि द्राहते द्राहेते द्राहन्ते द्राहसे द्राहेते द्राहत्वे द्राहे द्राहावहे द्राहामहे। लिटि दद्राहे दद्राहाते दद्राहिरे दद्राहिषे दद्राहाते दद्राहिध्वे दद्राहिढ्वे दद्राहिषे दद्राहे दद्राहिवहे दद्राहिमहे। लुट् द्राहिता द्राहितारो द्राहितारः द्राहितासे द्राहितासाथे द्राहिताध्वे द्राहिताहे द्राहितास्वहे द्राहितास्महे। ततः लृट् द्राहिष्यते द्राहिष्येते द्राहिष्यन्ते द्राहिष्यसे द्राहिष्येथे द्राहिष्यध्वे द्राहिष्ये द्राहिष्यावहे द्राहिष्यामहे। ततः लोट् द्राहतां द्राहेतां द्राहन्तां द्राहस्व द्राहेतां द्राहध्वं द्राहै द्राहावहै द्राहामहै। लङ् अद्राहता अद्राहेताम् अद्राहन्त अद्राहताः अद्राहेताम् अद्राहध्वम् अद्राहे अद्राहावहि अद्राहामहि। ततः लिङ् द्राहेत द्राहेयातां द्राहेरन् द्राहेथाः द्राहेयातां द्राहेध्वम् द्राहेय द्राहेवहि द्राहेमहि। आशिलिङ् द्राहिशीष्ट द्राहिषीयास्तां द्राहिषीरन् द्राहिशीष्ठाः द्राहिषीयास्तां द्राहिषीध्वं द्राहिषीढ्वं द्राहिषीय द्राहिषीवहि द्राहिषीमहि। लुङ् अद्राहिष्ट अद्राहिषाताम् अद्राहिषत अद्राहिष्ठाः अद्राहिषाताम् अद्राहिढ्वम् अद्राहिध्वम् अद्राहिषि अद्राहिष्वहि अद्राहिष्महि। ततः लृङ् अद्राहिष्यत अद्राहिष्येताम् अद्राहिष्यन्त अद्राहिष्यथाः अद्राहिष्येताम् अद्राहिष्यध्वम् अद्राहिष्ये अद्राहिष्यावहि अद्राहिष्यामहि इति एतद्धातोः विशेषः। अग्रे तत्र व्याख्याता कथयति काश्रुधातुस्तु शकारान्तः प्लिहधातुरिदुपधः प्लिहधातुस्तु पूर्वं प्रवृत्तः काश्रुधातुः अनन्तरं वर्तते अधुना शकारान्तः वर्तते दीप्त्यर्थकः तस्य लिटः एकं रूपं मूले प्रदत्तं वर्तते चकाशे इति। तत्र आम् काशते काशेते काशन्ते काशसे काशेथे काशध्वे काशे काशावहे काशामहे इति लटि रूपाणि भवन्ति। लिटि चकाशे इति रूपं प्रदत्तं वर्तते। अन्यानि रूपाणि चकाशे चकाशे चकाशाते चकाशिरे चकाशिषे चकाशाथे चकाशिध्वे चका एवम् अस्य इण्णन्तत्वं नास्ति खलु अतः चकाशिध्वे इत्येव रूपम्। चकाशे चकाशे चकाशिवहे चकाशिमहे एवं खलु। लुटि काशिता काशितारो काशितारः काशितासे काशितासाथे काशिताध्वे काशिताहे काशितास्वहे काशितास्महे। लृटि काशिष्यते काशिष्येते काशिष्यन्ते काशिष्यसे काशिष्येथे काशिष्यध्वे काशिष्ये काशिष्यावहे काशिष्यामहे। ततः लोट् काशतां काशेतां काशन्तां काशस्व काशेतां काशध्वं काशै काशावहै काशामहै। ततः लङ् अकाशत अकाशेताम् अकाशन्त अकाशथाः अकाशेताम् अकाशध्वम् अकाशे अकाशावहि अकाशामहि। ततः विधिलिङ्गलकारः काशेत काशेयातां काशेरन् काशेथाः काशेयातां काशेध्वं काशेय काशेवहि काशेमहि। ततः आशिलिङ्गलकारः काशीश नैव एवं काशिशिष्ट काशिशीयास्तां काशिशीरन् काशिशिष्ठाः काशिशीयास्तां काशिशीध्वं काशिशीय काशिशीवहि काशिशीमहि। ततः लुङ्लकारः अकाशिष्ट अकाशिषाताम् अकाशिषत अकाशिष्ठाः अकाशिषाथाम् अकाशिध्वम् अकाशिषि अकाशिष्वहि अकाशिष्महि। ततः लृङ् अकाशिष्यत अकाशिष्येताम् अकाशिष्यन्त अकाशिष्यथाः अकाशिष्येथाम् अकाशिष्यध्वम् अकाशिष्ये अकाशिष्यावहि अकाशिष्यामहि। सम्यक्। ततः अग्रे भवति
ऊहवितर्के इति इत्यस्ति। अतः लटि तत्र ऊहते ऊहेते ऊहन्ते ऊहसे ऊहेते ऊहध्वे ऊहै ऊहे ऊहावहे ऊहामहे। अयम् इजादिः गुरुमाश्च अतः आम् प्रत्ययः भवति। ततः कृभ्वादिनां तत्र अनुप्रयोगः। व्याख्याता कथयति ऊहवितर्के युक्त्या अर्थनिर्णयो वितर्कः। अनुक्तमपि ऊहति पण्डितो जनः इत्यत्र तु अनुदात्तेत्वलक्षण आत्मनेपदम् अनित्यम् इति बोध्यम् इति पूर्वं परिभाषा पठिता खलु। अतः परस्मैपदत्वेनापि क्वचित् श्रूयते इति भावः। परस्मैपदित्वेनापि अयं धातुः अस्य धातोः प्रयोगः दृश्यन्ते, परन्तु प्रसिद्धिस्तु आत्मनेपदित्वेन एव। अतः ऊहाञ्चक्रे ऊहाञ्चक्राते ऊहाञ्चक्रिरे ऊहाञ्चकृषे ऊहाञ्चक्राते ऊहाञ्चक्रिढ्वे ऊहाञ्चक्रे ऊहाञ्चकृवहे ऊहाञ्चकृमहे। भुवः अनुप्रयोगे ऊहां बभूव ऊहां बभूवतुः ऊहां बभूवुः ऊहां बभूविथ ऊहां बभूवथुः ऊहां बभूव ऊहां बभूव ऊहां बभूविव ऊहां बभूविम। ततः लिटि एव असः अनुप्रयोगः। ऊहामास ऊहामासतुः ऊहामासुः ऊहामासिथ ऊहामासथुः ऊहामास ऊहामास ऊहामासिव ऊहामासिम। ततः लुट् ऊहिता ऊहितारौ ऊहितारः ऊहितासे ऊहितासाथे ऊहिताद्वे ऊहितास्वहे ऊहिताहे ऊहितास्वहे ऊहितास्महे। लृट् ऊहिष्यते ऊहिष्येते ऊहिष्यन्ते ऊहिष्यसे ऊहिष्यथे ऊहिष्यद्वे ऊहिष्ये ऊहिष्यावहे ऊहिष्यामहे। ततः अग्रे भवति तत्र लोट्। एवं लोट् भवति। ऊहताम् ऊहेताम् ऊहन्ताम् ऊहस्व ऊहेताम् ऊहध्वम् ऊहै ऊहावहै ऊहामहै। लङ् अस्ति आटश्च आडजादीनाम् इति स्मर्तव्यम्। अतः औहत औहेताम् औहन्त औहथाः औहेताम् औहध्वम् औहे औहावहि औहामहि। लिङ् ऊहेत ऊहेयाताम् ऊहेरन् ऊहेथाः ऊहेयाथाम् ऊहेध्वम् ऊहेय ऊहेवहि ऊहेमहि। आशीलिङ् ऊहिशिष्ट ऊहिषीयास्ताम् ऊहिषीरन् ऊहिशिष्ठाः ऊहिषीयास्ताम् ऊहिषीध्वम् ऊहिषिध्वम्। यतोहि इण्णन्तः आगतः एषः पुनः। अतः लिटि अपि तत्र नैव लिटि प्रसङ्गः नास्ति। अस्तु, विभाषेटः इत्यस्य प्रसङ्गः नास्ति इति भावः। अस्तु, ततः अग्रे ऊहि तत्र आश्लिङ्गः उत्तमपुरुषे ऊहिषीय ऊहिषिवहि ऊहिषीमहि। ततः लुङ् औहिष्ट औहिषाताम् औहिषत औहिष्ठाः औहिषाथाम् औहिध्वम् औहिढ्वम् औहिषि औहिष्वहि औहिष्महि। अथवा लिटि अपि प्रसङ्गः अस्ति वा द्रष्टव्यं। ऊहाञ्चकृढ्वे नैव कृ इति अस्ति खलु। नास्ति इण्णन्तत्वम् अस्ति, परन्तु तदेव इणशीध्वं लुङ्टान् ध्वोङ्गात् इत्यस्य तत्र नित्यतया प्रवृत्तिः इति चिन्तयामि। अस्तु, अग्रे लृङ् औहिष्यत औहिष्येताम् औहिष्यन्त औहिष्यथाः औहिष्येथाम् औहिष्यध्वम् औहिष्ये औहिष्यावहि औहिष्यामहि। सम्यक्। ततः अग्रे धातुः भवति गाहूविलोडने। व्याख्याता कथयति गाहूधातोरुदित्वात् वेट् तदाह जगाहिषे जघाक्षे इति। तत्र लिटि आदौ लटि अत्र रूपाणि वदामः। गाहते गाहेते गाहन्ते गाहसे गाहेते गाहध्वे गाहे गाहावेः गाहामहे। तत्र लिटि जगाहे जगाहाते जगाहिरे तदेव स्वरति सूति धून्योदितो वा इत्यनेन वेट्त्वं भवति। एवं खलु। अतः तत्र आम् रूपद्वयमुक्तं खलु। जगाहिषे जगाक्षे इति। जगाहिषे इति रूपं तु
इटः पक्षे इडभावपक्षे तु व्याख्याता कथयति इडभावे जगाहसे इति स्थिते होढः नाम हकारस्य ढकारः भवति। ततः कथयति एकाचो वशो भज्यशन्तस्य तो इति भष्भावेन गस्य घः षड्होकः इति ढस्य कः सस्य शः अतः कषयोः क्ष इति भवति जगः क्षे इति रूपं भवति। सम्यक्। तर्हि मध्यमपुरुषस्य एकवचने जगाहिषे जगाक्षे इति रूपद्वयं भवति। सम्यक्। अग्रे कथयति व्याख्याता जगाहिढ्वे जगाहिध्वे तदेव इण्णन्तत्वमस्ति खलु अतः विकल्पेन रूपद्वयं भवति त्रयं भवति। अत्र इडभावपक्षे अपि रूपं भवति परन्तु द्विवचने किं रूपं जगाहिषे जगाक्षे जगाहिषे जगाहाथे इति द्विवचने खलु। बहुवचने त्रीणि रूपाणि जगाहिढ्वे जगाहिध्वे विभाषेटः इत्यनेन ध्वमः विकल्पेन मूर्धन्यत्वं भवति थकारस्य। यस्मिन् पक्षे इडागमः च न भवति तत्र जगाढ्वे इति रूपं भवति। तदेव व्याख्याता कथयन् अस्ति इडपक्षे विभाषेटः इति ढत्वविकल्पः इडभावे त्वाः जगः जगाढ्वे इति कथयति जगाहध्वे इति स्थिते हस्य ढः धस्य ष्टुत्वेन ढः गस्य घकारः पूर्वस्य ढस्य ढोडलोपः इति वक्ष्यमाणः लोपः। ढलोपसूत्रं द्विहैव पठितुं युक्तं नाम अत्रैव पठति स्म चेत् सम्यक् भवति स्म परन्तु अग्रे पठिष्यते तत् समीचीनम् अचिरेण पठिष्यते। आं तर्हि एतानि रूपाणि सिद्धानि खलु। जगाहिध्वे जगाहिढ्वे इति रूपद्वयम् अत्र पठितं खलु। आं तर्हि उत्तमपुरुषे जगाहे जगाहिवहे जगाहिमहे एवं खलु। तर्हि उत्तमपुरुषे अपि विकल्पेन रूपाणि न भवेयुः वा। जगाहिढ्वे जगाहिढ्वे इति रूपद्वयं तत्र पठितं। ततः प्रकृते उत्तमपुरुषे जगाहे इति तु एकवचने तदेव उत्तमपुरुषे जगाहे जगाहिवहे जगाहिमहे इति द्विवचने बहुवचने इटपक्षे एकं रूपम् इडभावपक्षे अपि रूपाणि भवेयुः खलु। स्वरति सूति धूयोदितो वा स्वरति सूति सूयति धूयोदितो वा तथा चेत् जघाढ्वहे जघाड्महे एवमपि रूपाणि भवेयुः वा इति अपि अत्र प्रक्रिया चिन्तनीया एवं खलु। तत्र मूले यद्यपि सर्वाणि रूपाणि न दत्तानि न च व्याख्यात्रा दत्तानि परन्तु अस्माभिः तु इडभावपक्षः अपि वसिमसि परतः अपि चिन्तनीयः खलु। यतः व म इति आदेशः भवति आर्धातुकस्येड् वलादेः इति विकल्पेन भवति स्वरति सूति इत्यनेन यतोहि ऊदित अयं धातुः अतः उत्तमपुरुषे द्विवचने बहुवचने अपि विकल्पेन ईट् अत्र इडागमः अत्र द्रष्टव्यः। सम्यक्। आम् अग्रे कथयति गाहिता एवं खलु। तत्र गाहिता गाहितारौ गाहितारः गाहिता से गाहिता साथे गाहिताध्वे गाहिता है गाहितास्वहे गाहितास्महे इत्येवं रीत्या रूपाणि भविष्यन्ति खलु। सम्यक्। यस्मिन् पक्षे इट् न भवति यतोहि उदित अयं धातुः तस्मिन् पक्षे अग्रे का व्यवस्था इति द्रष्टव्यं। व्याख्याता कथयति इड्पक्षे रूपम् इडभावे तु गाहता इति स्थिते ता नाम तदेव लुटः प्रक्रियया ता इति कथं लभ्यते इति वयं जानीमः। सम्यक्। अतः गाहता इति स्थिते हस्य ढत्वे नाम होढः इत्यनेन हकारस्य ढकारः भवति गाढता झषस्तथोर्धोतः इति तकारस्य धत्वे गाढधा ष्टुत्वेन धस्य ढत्वे गाढढः तथैति गाढढः इति स्थिते सूत्रमारभ्यते ढोढे लोपः इति। तत्र ढः इति प्रथमान्तं भवति ढोढे लोपः एवं खलु। नैव ढः इति षष्ठ्यन्तं भवति एवं खलु। अतः ढे इति सप्तम्यन्तं भवति। सम्यक्। लोपः इति प्रथमान्तं भवति। लोपः प्रथमान्तं विधीयमानं पदं भवति। अस्तु। लोपः विधीयमानः अस्ति। व्याख्याता कथयति ढः इति षष्ठ्यन्तं तदाह ढस्येति सूत्रार्थः द्रष्टव्यः। ढस्य लोपः स्यात् ढे परे। अतः गाढढः इत्यवस्थायां
ढकारस्य लोपः भवति। कथयति इति पूर्वढकारस्य लोपे गाढः इति रूपं सम्यक् गाढ़ा इति भवति। गाढ़ा गाढ़ा रू गाढ़ा रहा गाढ़ा से गाढ़ा साथे गाढ़ा द्वे गाढ़ा हे गाढ़ा स्वहे गाढ़ा स्महे इति लिटः अभावपक्षरूपाणि भविष्यन्ति। कथयति ढलोपे ष्टुत्वस्य असिद्धत्वं तु न भवति तथा सति ढलोपविधिवैयर्थ्यात् ष्टुत्वं तु प्रकृते भवत्येव इति भावः। असिद्धत्वात् न भवति इति नास्ति। ढकारस्य ष्टुत्वेन ढकारः कृतः खलु सः सिद्धः एव इति भावः। अग्रे उच्यते घाक्ष्यते तत्र आदौ लिटः पक्षे रूपाणि भवन्ति खलु लृटि अपि तत्र गाहिष्यते गाहिष्येते गाहिष्यन्ते गाहिष्यसे गाहिष्येथे गाहिष्यद्भ्य गाहिष्ये गाहिष्यावहे गाहिष्यामहे इति तु इडः पक्षे। अग्रे कथयति इडभावपक्षे हस्य ढः एवं खलु हकारस्य ढकारः भवति। का स्थितिः तत्र गाढ ते स्यते स्यते इति भवति खलु स्यते गाढस्यते गस्य भष् घकारः घाढस्यते एवं खलु ढस्य कः षडोः कः सि इत्यनेन घाकस्यते सस्य शः आदेशप्रत्ययोः घाक्ष्यते कषयोः संयोगे क्ष घाक्ष्यते सम्यक्। अतः कथं रूपाणि घाक्ष्यते घाक्ष्येते घाक्ष्यन्ते घाक्ष्यसे घाक्ष्येथे घाक्ष्यद्भ्ये घाक्ष्ये घाक्ष्यावहे घाक्ष्यामहे इति तत्र गाहु विलोडने इत्यस्य धातोः लृटि इडभावपक्षे रूपाणि भवन्ति सम्यक्। अग्रे कथयति घाक्षिष्ट मूले रूपं दत्तं खलु परन्तु ततः पूर्वम् अन्येपि लकाराः वर्तन्ते किल लोट् तत्र वलादिः आर्धधातुकसंज्ञकः न भवति यतोहि सार्वधातुकलकारः सः। अतः गाहतां गाहेतां गाहन्तां गाहस्व गाहेतां गाहध्वं गाहै गाहावहै गाहामहै एवं रूपाणि भवन्ति सम्यक्। ततः अग्रे भवति लङ्लकारः अगाहत अगाहेताम् अगाहत अगाहेताम् अगाहन्त अगाहथाः अगाहेताम् अगाहध्वम् अगाहे अगाहावहि अगाहामहि अगाहे अगाहावहि अगाहामहि एवं खलु एवं। अग्रे लिङ्लकारः भवति सोऽपि सार्वधातुकलकारः एव। अतः गाहेत गाहेयातां गाहेरन् गाहेथाः गाहेयाथां गाहेत्वं गाहेय गाहेवहि गाहेमहि समीचीनं। ततः अग्रे भवति लृङ्लकारः एवं खलु घाक्षिष्टा इति नैव आशिलिङ्लकारः भवति खलु अतः आर्धातुकलकारः वर्तते। अतः विकल्पेन इटः पक्षरूपाणि भविष्यन्ति गाहिशीष्ट गाहिशीयास्तां गाहिशीरन् गाहिशीष्ठाः गाहिशीयास्तां गाहिशीध्वं गाहिशीढ्वं गाहिशीय गाहिशीवहि गाहिशीमहि एवं रूपाणि सम्यक्। इडभावपक्षे घाक्षीष्ट इति एकं रूपं प्रदत्तं वर्तते मूले नैव रूपद्वयमपि दत्तं गाहिशीष्ट इति इटः पक्षे घाक्षीष्ट इति इडभावपक्षे रूपं कथयति आशीलिङ्गि सियुटि इडभावपक्षे हस्य ढः गस्य भष् घकारः ढस्य कः सस्य शः इति भावः सम्यक्। नाम यथा पूर्वं प्रक्रियाः पठिताः तद्वदेव लृटि इत्यादिषु लृटि लिटिव आं तर्हि कथं रूपाणि घाक्षिष्ट घाक्षीयास्तां घाक्षीरन् घाक्षिष्ठाः घाक्षीयास्तां घाक्षीध्वं घाक्षीढ्वं घाक्षीय घाक्षीवहि घाक्षीमहि। ततः लुङ् भवति लुङः इटः पक्षे रूपं प्रदत्तम् अगाहिष्ट एवं खलु। तर्हि अत्र रूपाणि अगाहिष्ट अगाहिषाताम् अगाहिषत अगाहिष्ठाः अगाहिषाताम् अगाहिध्वम् अगाहिढ्वम् अगाहिषि अगाहिष्वहि अगाहिष्महि समीचीनम्।
तदनन्तरं आम् इडभावपक्षे व्याख्याता कथयति अगाहिष्ट इत्यत्र कथयति सिचः इट् सस्य शः तस्य शका तस्य ष्टुत्वेन टकारः भवतु नाम इडभावपक्षे आह अगाढः इति नाम इट् यस्मिन् पक्षे न भवति तस्मिन् पक्षे अगाढः इति रूपं भवति इति भावः एवं खलु तत्र आम् कथयति अगाः सत इति स्थिते नाम इडः अभावपक्षे स अत्र सिच् वर्तते कथयति सिचः इडभावे झलोजलि इति लोपः ढत्व ष्टुलोपः नाम होढः झषस्तोर्तोतः ष्टुनाष्टुः ढोडे लोपः इति भावः क्रमशः अतः अगाढः इति रूपं भवति सलोपात् पूर्वं भष्भावस्तु न भष्भावस्य असिद्धतया झलोझलि इति सलोपस्य पूर्वं प्रवृत्तेः इति तत्र उच्यते एवं खलु न च कृतेऽपि सलोपे प्रत्ययलक्षणेन सकारवर्गत्वात् भष्दुर्वारः इति शङ्क्यं वर्णाश्रये प्रत्ययलक्षणाभावात् इति भावः अतः अगाढ इत्येव रूपं भवति इति भावः द्विवचने अघाक्षाताम् इति रूपम् उक्तं वर्तते एवं खलु तत्र कथयति इडभावपक्षे ढषकषाः ढघकषाः नाम ढत्वं घत्वम् अर्थात् भष्भावः एवं खलु कत्वं षडोः कहसि षत्वम् अर्थात् आदेशप्रत्ययोः अतः अघाक्षाताम् इति द्विवचने रूपं भवति अतः अगाढः अघाक्षातां बहुवचने अघाक्षता इति कथयति अघाक्षता पूर्वत् एवं खलु आत्मनेपदेष्वनतः इति तु स्मर्तव्यम् मध्यमपुरुषस्य एकवचनस्य रूपं प्रदत्तं वर्तते अगाढाः इति कथयति धास् सिच् इडभावे सलोपः एवं खलु ढत्वष्टुलोपाः अगाढाः इति रूपं भवति अगाढाः इति मध्यमपुरुषस्य एकवचने भवति द्विवचने अघाक्षाथाम् इति रूपं यथा अघाक्षाताम् इति साधितं खलु तद्वत् इदं बहुवचने ध्वं प्रत्ययः भवति खलु तत्र रूपम् अस्ति ध्वमि कथयति ध्वमि इडभावपक्षे सलोपः सम्यक् ढत्वष्टुत्वढलोपाः अतः अघाढ्वम् इति रूपं भवति कथयति ध्वमम् आश्रित्य ढलोपात् पूर्वं भष्भावः भवति इति भावः अतः गकारस्य घकारः भवति इति अघाढ्वम् इति रूपं भवति इति भावः सम्यक् अघाक्षि उत्तमपुरुषस्य एकवचनस्य रूपं कथयति इडभावे हस्य ढः सम्यक् एवं खलु भष्भावः ढस्य कः सस्य षत्वम् इति भावः मानवः अघाक्षि इति रूपं भवति ततः अघाक्ष्वहि अघाक्ष्महि एतद् अपि रूपद्वयम् अवगन्तव्यम् लृटः रूपं कथयति अयमपि आर्धधातुकलकारः अथवा विकल्पेन इट् कथयति अगाहिष्यत अगाहिष्येताम् अगाहिष्यन्त अगाहिष्यथाः अगाहिष्येथाम् अगाहिष्यध्वम् अगाहिष्ये अगाहिष्यावहि अगाहिष्यामहि समीचीनम् एवमेव तत्र इडभावपक्षे अपि रूपं प्रददाति अघाक्षता इति अघाक्षता अघाक्ष्येताम् अघाक्ष्यन्त अघाक्षथाः अघाक्ष्येथाम् अघाक्षध्वम् अघाक्ष्ये अघाक्ष्यावहि अघाक्ष्यामहि समीचीनम् अग्रे पुनः उदितधातुः वर्तते अग्रिमः धातुः कथयति गृहूधातु रुदित् ऋदुपधः सम्यक् उदित् वर्तते अतः ऋदुपदः वर्तते समीचीनं तत्र लटि ऋदुपदः अतः पुगन्तलघुपदस्य चेति गुणः भविष्यति तदेव कथयन्नस्ति अग्रे लटस्तिपिशपि लघुपदगुणे रपरत्वं सम्यक् रपरः इत्यनेन रपरस्सन् गुणः प्रवर्तते इति भावः अतः लटि अत्र ग्रहते गृह्यते गृहन्ते गृहसे गृह्यते गृहद्वे गृहे गृहावहे गृहामहे इत्यादीनि
रूपाणि तत्र भवन्ति। समीचीनं। ततः अग्रे भवति जगृह इति, एवं खलु। तत्र जगृहे इत्यस्ति खलु, मूले रूपं प्रदत्तं वर्तते लिटः। मूले एकं रूपं जगृहे इति रूपं प्रदत्तं वर्तते। तत्र अयं यः धातु उदित् वर्तते खलु, अतः आर्धधातुकस्य विकल्पेन इडागमः अत्र भविष्यति, एवं किल। तर्हि प्रकृते जगृहे इत्यवस्थायां नाम गृह गृह ए, गृहु इति अस्ति खलु, गृह गृह ए, गृ गृह ए, उरुत् गर गृह ए, अभ्यासस्य ग गृह ए, अभ्यासकार्यं नाम तदेव कुहोश्चुः जगृह ए, जगृह ए इत्यवस्थायां तत्र प्रकृते कथयति अग्रे असंयोगाल् कित् इति कित्वात् गुणाभावः इति। असंयोगाल् लिट् इत्यनेन गुणाभावः, गुणः न भवति इति भावः कथयति। न च कित्वात् परत्वात् गुणः शङ्क्यः। नाम असंयोगाल् लिट् इति विधानापेक्षया परत्वात् गुण एव आदौ अत्रापि भवेत्। ऋतुपदेभ्यः लिटः कित्वं गुणात् पूर्वप्रतिषेधेन इति वार्तिकादिति भावः, मूले उक्तमेव खलु। ऋतुपदेभ्यः लिटः कित्वं गुणात् पूर्वप्रतिषेधेन इति वार्तिकं पूर्वमपि पठितं खलु। ऋतुपदेभ्यः लिटः कित्वं गुणात् पूर्वप्रतिषेधेन भवति इति, नाम कित्वं पूर्वं प्रवर्तते इति भावः। अतः तत्र कित्वे सति गुणाभावः, नाम गुणः न भवति इति भावः कथयति। उदित्वात् इट् विकल्पं मत्वा आह जगृहिषे जघृक्षे इति, नाम इदानीं लिट् आर्धधातुकः वलादिः यदि परतः वर्तते तर्हि विकल्पेन आडागमः भवति इति भावः। अतः क्षन्तव्यम्, इडागमः भवति इति भावः। इडागमपक्षे जगृहिषे इति रूपं भवति, तदभावपक्षे जघृक्षे इति रूपं भवति इति भावः। समीचीनम् इति। परन्तु एतद् मध्यमपुरुषस्य एकवचनम् अस्ति खलु, अस्माभिः प्रथमपुरुषस्य अन्यानि अपि रूपाणि वक्तव्यानि खलु इति चेत्, प्रथमपुरुषस्य एकवचने जगृहे इति रूपं खलु, द्विवचने जगृहाते, बहुवचने जगृहिरे इति रूपम्। इदानीं मध्यमपुरुषं प्रति आगच्छामः। जगृहिषे एवं खलु इति इटः पक्षे, तदभावपक्षे जघृक्षे इति भवति। तदेव कथयति अभ्यासे उरुदत्वं हलादिशेषः जष्टुम् इट् षत्वम् इडभावे तु नाम इटः पक्षे एतां रूपसिद्धिम् उक्तवान्। किम् अभ्यासे उरुदत्वं हलादिशेषः जष्टुम् इट् षत्वम् इडभावपक्षे कथयति। इडभावपक्षे तु ढत्व भष्भावकत्वषत्वानि इति, नाम तदेव थास् भवति, तस्य से इति भवति। जगृह से इत्यवस्थायाम् इट् न भवति, ढत्वं भवति, हकारस्य ढकारः, भष्भावेन गकारस्य घकारः भवति, होडः इत्यनेन नैव षडोकः इत्यनेन ढकारस्य ककारः भवति, तदनन्तरं षत्वं भवति, कषयोगे क्ष इति भवति, जघृक्षे इति रूपं भवति इति भावः। ध्वमि जगृढ्वे इति उक्तवान् खलु, व्याख्याता कथयति ध्वमि जगृहिवहे इति सिद्धवत्कृत्य इडभावे आह, नाम इटः पक्षे तु तत्र जगृहिवहे इत्येव रूपं ध्वमि परतः। तदभावपक्षे तु तत्र जगृढ्वे इति रूपं भवति। कथयति हस्य ढः भष्भावष्टुत्व ढत्व ढलोपाः इति भावः। अतः तत्र रूपं तत्र जगृढ्वे इति भवति। परन्तु द्विवचनस्थे अपि अत्र रूपं वक्तव्यं खलु, द्विवचनरूपं भवति जगृहाथे इति इत्यपि स्मर्तव्यम्। एकवचनं जगृहिषे जगृहाथे जगृहिषे जघृक्षे जगृहाथे जगृढ्वे जगृहिध्वे
जगृहे जगृहिवहे जगृह्वहे जगृहिमहे जगृह्महे इति लिटः रूपाणि अत्र ज्ञेयानि। अस्तु, लुटः आरभ्य अग्रे रूपाणि अग्रिमपाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे 10,000 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।